प्यारे भक्तों, काली माता का हिंदू धर्म शास्त्रों में विशेष महत्व है। माता काली को सभी प्रकार की नकारात्मक ऊर्जा एवं विनाश के लिए जाना जाता है। ऐसा कहा जाता है कि यदि कोई व्यक्ति माता काली के मंत्रों का जप प्रतिदिन करे तो उस व्यक्ति के जीवन में कभी किसी प्रकार का दुख नहीं आता। आज के इस कलयुग में अनेकों ऐसे लोग हैं जो आपकी सफलता से जलते हैं। वह आपको रोकने के लिए अनेकों ऐसे प्रयास करते हैं जो विनाशकारी हो सकते हैं, किंतु यदि आप माता काली के मंत्र का प्रतिदिन जप करते हैं तो आपके जीवन में किसी भी प्रकार की नकारात्मक ऊर्जा आपका कुछ नहीं बिगाड़ सकती। इसलिए आज हम आपको जो मंत्र सुनाने वाले हैं, इस मंत्र से माता काली शीघ्र प्रसन्न होती हैं। इस मंत्र से आपको वह सभी लाभ प्राप्त होंगे जो हर व्यक्ति अपने जीवन में चाहता है। धन, मान सम्मान, बच्चों का उज्ज्वल भविष्य, संतान सुख की प्राप्ति, कारोबार में वृद्धि, शत्रुओं का नाश, सब कुछ इस मंत्र के द्वारा आपको मिलेगा। बस इस मंत्र को आपको 108 बार प्रतिदिन जप करना है। एवं यदि किसी कारण से आप इस मंत्र को प्रतिदिन जप नहीं कर सकते तो इसे प्रतिदिन अपने मोबाइल में लगाकर 108 बार चलाएं। इस मंत्र को आप जितना अधिक अपने घर, दुकान, ऑफिस या आप जहाँ कहीं पर भी हैं चलाते हैं, उतना अधिक इस मंत्र की शक्ति आपको देखने को मिलेगी। तो चलिए इस मंत्र की शुरुआत करते हैं। हे माता काली, सर्वेषां प्रकाराणां नकारात्मकानां ऊर्जाणां नाशय। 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 हे माता काली, सर्वेषां प्रकाराणां नकारात्मकानाम् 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 ऊर्जाणां नाशय। हे माता काली, सर्वेषां प्रकाराणां नकारात्मकानां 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 ऊर्जाणां नाशय। हे माता काली, सर्वेषां प्रकाराणां नकारात्मकानाम् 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 ऊर्जाणां नाशय। हे माता काली, सर्वेषां प्रकाराणां नकारात्मकानां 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 ऊर्जाणां नाशय। हे माता काली, सर्वेषां प्रकाराणां नकारात्मकानाम् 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 ऊर्जाणां नाशय।